నా పేరు సంయుక్త. నేను గాంధీ మెమోరియల్ స్కూల్లో చదువుతున్నాను. నేను 6వ తరగతిలో చదువుతున్నాను. ఇప్పుడు నేను ఉచ్చరించబోయేది 3వ అధ్యాయం కర్మయోగం. ఓం శ్రీ పరమాత్మనే నమః. అథ తృతీయోధ్యాయః కర్మయోగః. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే. తదేకం వద నిశ్చిత్య येन श्रेयोऽहमाप्नुयाम्. श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ. ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्. न कर्मणः मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते. न च सन्न्यसनादेव सिद्धिं समधिगच्छति. न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्. कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः. कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन्. इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन. कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते. नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः. शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः. यज्ञार्था कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः. तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर. सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः. अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक. देवान् भावयतानेन ते देवान् भावयन्तु वः. परस्परं भावयन्तः श्रेयः परमवाप्स्यता. इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः. तैर्दत्तान् प्रदायेभ्यः यो भुङ्क्ते तेन एव सः. यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः. भुञ्जते ते त्वगं पापाः ये पचन्त्यात्मकारणात्. अन्नाद् भवन्ति भूतानि पर्जन्यादन्न सम्भव. यज्ञाद् भवति पर्जन्यः यज्ञकर्म समुद्भवः. कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम्. तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्. एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः. अघायुरिन्द्रियारामः मोघं पार्थ स जीवति. यस्मात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः. आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते. नैव तस्य कृते नार्थः नाकृते नेह कश्चन. न चास्य सर्वभूतेषु कश्चिदार्थव्यपाश्रयः. तस्मादसक्त सततं कार्यं कर्म समाचर. असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषाः. कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः. लोकासङ्ग्रहमेवापि సంపస్యాన్ కర్తుమర్హసి. అందరికీ ధన్యవాదములు.